श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते। अविज्ञातस्वरूपाय कैवल्यायामृताय च। नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः। ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च। गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे। तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे। नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने। क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने। नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह। तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव। ईशत्वया वास्यमिदं हि सर्वं। नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते। अविज्ञातस्वरूपाय कैवल्यायामृताय च। नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः। ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च। गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे। तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे। नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने। क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने। नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह। तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः।
चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते अविज्ञातस्वरूपाय कैवल्यायामृताय च नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत् विश्वभूतानि ते पादः शिरो द्यौः समवर्तत नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते अविज्ञातस्वरूपाय कैवल्यायामृताय च नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः।
अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव। ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते। अविज्ञातस्वरूपाय कैवल्यायामृताय च। नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः। ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेच्छया पुरुषाय च। गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे। तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे। नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने। क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने। नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव। ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते। अविज्ञातस्वरूपाय कैवल्यायामृताय च। नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः। ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेच्छया पुरुषाय च। गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे। तमोरूपाय रुद्राय
स्थितिसर्गान्तकारिणे नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः अर्वाचीन पराचीन विश्वरूपाय ते नमः अचिन्त्य नित्यरूपाय सदसत्पतये नमः नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत् विश्वभूतानि ते पादः शिरो द्यौः समवर्तत नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते अविज्ञातस्वरूपाय कैवल्यायामृताय च नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः कालात् पराय कालाय स्वेच्छया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः अर्वाचीन पराचीन विश्वरूपाय ते नमः अचिन्त्य नित्यरूपाय सदसत्पतये नमः नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत् विश्वभूतानि ते पादः शिरो द्यौः समवर्तत नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते अविज्ञातस्वरूपाय कैवल्यायामृताय च नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः
ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव। ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते। अविज्ञातस्वरूपाय कैवल्यायामृताय च। नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः। ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव। ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते।
अविज्ञातस्वरूपाय कैवल्यायामृताय च नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः। स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने। नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं सर्वस्तुतिस्तव्य इह त्वमेव। ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु। श्रीमहाकालस्तुतिः। ब्रह्मोवाच नमोऽस्त्वनन्तरूपाय नीलकण्ठ नमोऽस्तु ते। अविज्ञातस्वरूपाय कैवल्यायामृताय च नान्तं देवा विजानन्ति यस्य तस्मै नमो नमः। यं न वाचाः प्रशंसन्ति नमस्तस्मै चिदात्मने। योगिनो यं हृदः कोशे प्रणिधानेन निश्चलाः ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात् पराय कालाय स्वेक्षया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे। विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमोरूपाय रुद्राय स्थितिसर्गान्तकारिणे नमो नमः। स्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने। नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीन पराचीन विश्वरूपाय ते नमः। अचिन्त्य नित्यरूपाय सदसत्पतये नमः। नमस्ते भक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं वेदास्तव वेदोऽखिलं जगत्। विश्वभूतानि ते पादः शिरो द्यौः समवर्तत। नाभ्या आसीदन्तरिक्षं लोमानि च वनस्पतिः। चन्द्रमा मनसो जातश्चक्षुः सूर्यस्तव प्रभो। त्वमेव सर्वं त्वयि देव सर्वं
सर्वस्तुतिस्तभ्य इह त्वमेव ईशत्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते। श्रीशिवार्पणमस्तु।